हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मण भरत शत्रुघ्न हनुम समेत श्रीरामचंद्र स्वामिने नमः. श्रीमद् वाल्मीकि रामायणं सुन्दरकाण्डं 63 सर्ग मधुवनभङ्गनिवेदनम्. ततो मूर्धना निपतितं वानरं वानरशपः दुष्टैवोन्निघ्नहृदयो वाक्यमेतदुवाचः. उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयो पतितो मम अभयं ते भवद्वीरा सर्वमेवाभिधीयतां. सदु विश्वासितस्तेन सुग्रीवेण महात्मना उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीद नैवर्चरसा राजन् न त्वया नाभिमानिना वनं निःसृष्टपूर्वं हि भक्षितं तच्च वानरैः येभिः प्रदर्शिताश्चैव वानरा वानरक्षिभिः मधून्यचिन्तयित्वयमान् भक्षयन्ति पिबन्ति च शिष्टमत्रापविध्यन्ति भक्षयन्ति तथा परे निव्याज्यमानस्ते सर्वे भृवो वै दर्शयन्ति हि इमे हि संरब्धतरास्तथा तैः सम्प्रदर्शिताः वारयन्दो वनात् तस्मात् क्रुद्धै वानरपुङ्गवैः ततस्तैर्बहुवीर्वीरैर्वानरैर्वानरशभां संरक्तनयने क्रोधात् धरया प्रविचारिताः पाणिभिर्निहता केचिज्जानुभिराहताः प्रकृष्टास्य यदा कामं देवमार्गं च दर्शिताः एवमेते हता शूराः त्वयि तिष्ठति भर्तरीं कृष्णं मधुवनं चैव प्रकामं तैः प्रवक्ष्यते एवं विज्ञाप्यमानन्दं सुग्रीवं वानरशभम् अपृच्छत्तं महाप्राज्ञो लक्ष्मणा परवीरः किमयं वानरो राजन् वनवा प्रत्युपस्थितः तं चात्तमभिनिर्दिश्य दुःखितो वाक्यमब्रवीत् एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः आर्य लक्षणसम्प्राह वीरो दधिमुखः कविः अङ्गदप्रमुखैर्वीरैर्भक्षितं मधुवानरैः वनं यदाभिन्नास्ते साधितं कर्मवानरैः दृष्ट्वा देवी न सन्देहो न च अन्येन हनुमता न हन्य साधने हेतुः कर्मणोऽस्य हनूमतः कार्यसिद्धिर्मदिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यं च सुतं चापि प्रतिष्ठितं जाम्बवान् यत्र नेता स्यात् अङ्गदश्च महाबलः हनुमांश्चाप्यतिष्ठाता न ह्यस्य गतिरन्यथा अङ्गदप्रमुखैर्वीरैर्हतं मधुवनं किल विचित्य दक्षिणामाशाम् आगतैर्हरिपुङ्गवैः नैषामकृतकृत्यानाम् ईदृशा स्यादुपक्रमः आगतैश्च प्रमदिनं यथा मधुवनं हितैः दर्शितं च वनं कृष्णम् उपयुक्तं च वानरैः वारयन्तश्च सहितास्था तथा जानुभिराहताः एतदर्थमयं प्राप्तो वक्तुं मधुरवागिह नान्नादधिमुखो नामां हरिप्रख्यातविक्रमः दृष्टा सीता महाबाहो सौमित्रे पश्यतत्तदः अभिगम्य तथा सर्वे पिबन्ति मधुवानराः न चाप्यदृष्ट्वा वैदेहीं विश्रुता पुरुषशभा वनं दत्तवरं दिव्यं दर्शेयुर्वनौकसः श्रुत्वा कर्णसुखं वाणीं सुग्रीववदनाच्युतां प्रहृष्यदभृशं रामो लक्ष्मणश्च महायशाः श्रुत्वा दधिमुखस्येदं वचनं सम्प्रहृष्य सः उत्तरं वनपालं च सुग्रीवा प्रत्यभाषदा प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः
मर्षणीयं च मे तेषां चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं हनुमत्प्रधानान् साघामृगांस्तान् मृगराजदर्पान् दुष्टं कृतार्थं सह राघवाभ्यं शोधं च सीतादिगमे प्रवृत्तिम् प्रीतिस्पीदाक्षो सम्भ्रष्टो कुमारो दृष्ट्वा सिद्धार्थो वानराणां च राजा अङ्गैः संहृष्टे कर्मसिद्धिं विदित्वा बाह्वारा सन्नांसो अधिमात्रं ननन्द इति श्रीमद्रामायणे सुन्दरकाण्डे 63 सर्गः। हरे हरे राम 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 हरे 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 कृष्ण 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 हरे हरे सर्वं श्रीकृष्णार्पणमस्तु।